प्रायशः 65 वर्षाणि 70 वा वर्षाणि नाट्यशास्त्रम् अधीयानस्य मे व्यतीतानि। मया एतद् अनुभूतं यत् नाट्यशास्त्रं मनुष्याणां मुक्तये वर्तते। यावत् यावत् नाट्यशास्त्रस्य अध्ययनं विधीयते तावत् तावत् मुक्तिः प्राप्यते। चेतनाया बन्धनानि अपगतानि भवन्ति। यथा यथा नाट्यशास्त्रम् अहम् अध्येमि तथा तथा कियान् अल्पज्ञो अहम् अस्मि इत्यपि मया अनुभूयते। किन्तु किञ्चित् यथा यथा अज्ञाननाशः भवति तथा तथा मुक्तेरपि अनुभवः भवति। अतएव स्वकीय मुक्तेः कृते नाट्यशास्त्रम् अध्येतव्यम्। यद्यपि वेदान्तस्य अध्ययनेनापि क्वचित् मुक्तिः स्यात्, अन्येषां शास्त्राणाम् अध्ययनेनापि मुक्तिः स्यात्, किन्तु नाट्यशास्त्रं यथा सुगमद्वारं मुक्तेः उद्घाटयति, मुमुक्षूणां कृते राजमार्गम् उद्घाटयति, इयं सा मोक्षमाणानाम् अजिह्वा राजपद्धतिः इति भर्तृहरिणा यत् कथितं शब्दब्रह्माराधकानां कृते तदेव नाट्यशास्त्रस्य अध्येतॄणां कृतेपि विनियोजयितुं शक्यते। यतोहि नाट्यशास्त्रेपि तदेव शब्दब्रह्म आराध्यते अस्माभिः। तो नाट्यशास्त्रस्य इदमेव दर्शनं यत् आधुनिकमानवतायाः कृते, आधुनिकविश्वस्य कृते नितराम् उपादेयं वर्तते, यद् मानवतायाः मुक्तये कला भवति। नाट्यशास्त्रं नाट्यकलापि मानवतायाः मुक्तये भवति। दुःखार्तानां शमार्तानां शोकार्तानां तपस्विनां विश्रामजननं लोके नाट्यमेतद् भविष्यति इति ब्रह्मणो मुखात् प्रथमे अध्याये उक्तम्। तत्र विश्रामः चित्तवृत्तीनां विश्रामः तेन मुक्तिः। एतद् नाट्यं सर्वेषां सामान्यजनानां कृते मुक्तये स्यात्। अतएव पंचमो वेदः नाट्यम् इति तत्र सप्रमाणं साधितं। चतुर्भ्यो वेदेभ्यः प्रतिवेदात् एकमेकं तत्त्वम् आदाय पंचमस्य नाट्यवेदस्य सृष्टिः ब्रह्मणा कृता इति प्रथमे अध्याये सूचितम्। जग्रापाठ्यं ऋग्वेदात् सामभ्यो गीतिमेव च यजुर्वेदाद् अभिनयान् रसान् अथर्वणादपि। ऋग्वेदात् पाठ्यं सामभ्यो गीतिं यजुर्वेदाद् अभिनयान् रसांश्च अथर्वणादादाय नाट्यस्य पंचमवेदस्य सृष्टिर्ब्रह्मणा कृता। चारों वेदों से एक एक तत्व लेकर के पांचवें वेद नाट्य वेद की सृष्टि ब्रह्मा ने की। अतएव नाट्यस्य वेद रूपता तत्र साधिता। तो वेदैः मुक्तिः प्राप्यते। वेदानां विनियोगः मनुष्यस्य मुक्तये भवति, अपूर्वस्य उपलब्धये भवति। तथैव नाट्यवेदस्यापि विनियोगः मनुष्याणां मुक्तये भवति इति अभिनवगुप्तेन कथं मुक्तिः प्राप्यते। नाट्यप्रयोक्तृभिः, नाट्यशास्त्राध्येतृभिः, नाट्यस्य ये कर्तारः सन्ति, कवयः सन्ति, ते सर्वे पुरुषार्थ प्राप्तिं कुर्वन्ति। तो पुरुषार्थ प्राप्ति कथं भवति इति तार्किकदृष्ट्या भरतस्य व्याख्यां कुरुता अभिनवगुप्तेन तत्र साधितं। भरतेनापि कथितं क्वचित् धर्मः, क्वचित् क्रीडा, क्वचित् अर्थः, क्वचित् क्षमः। अत्र चतुर्णामपि पुरुषार्थानां तत्र प्राप्तिर्भवति। तेषु पुरुषार्थेषु मनुष्यस्य प्रवृत्तिर्भवति। तो पुरुषार्थमार्गे सञ्चरन् मनुष्यः मुक्तिमार्गे तत्र अन्ततः प्रयाति इति नाट्यशास्त्रस्य अभ्यासेन, नाट्यप्रयोगेन, कला साधनया कथं मनुष्याणां मुक्तिर्भवति इति तत्र तार्किकदृष्ट्या साधितं। यतोहि पुरुषार्थस्य उपलब्धिं विना रसास्वादो न भवति। केवलं चित्तरञ्जनाय नाट्यं न भवति। यत्र यत्र केवलं मनोरञ्जनम्, एंटरटेनमेंट मात्रं यत्र भवति तत्र रसो न भवति। रसास्वादः यदि भवति तर्हि पुरुषार्थप्राप्तिरवश्यं स्यात् इति भरतमुनिना उक्तं। यच्चत्वारः मूलरसाः सन्ति, शृङ्गारः, वीरः, अद्भुतः, बीभत्सश्च, एते चत्वारो मूलरसाः। एते चत्वारो ये मूलरसाः सन्ति ते प्रत्येकम् एकेकेन पुरुषार्थेन सम्बद्धाः सन्ति। शृङ्गारः कामपुरुषार्थेन, रौद्रः अर्थपुरुषार्थेन, वीरः धर्मपुरुषार्थेन और बीभत्सश्च मोक्षपुरुषार्थेन सम्बध्यते। तो शृङ्गारस्य यदि सम्यक् अभ्यासः कृतः तर्हि कामपुरुषार्थस्य प्राप्तिः। कामपुरुषार्थोऽपि मुक्तये भवति। यतोहि तत्र यत् प्रेम आविर्भावः भवति कामपुरुषार्थस्य साधनया जीवने प्रेम्णः यः आविष्कारः भवति तेनापि मनुष्यस्य चित्तं निष्कलुषं भवति। यतोहि पावनं प्रेम यदि उत्पद्यते तर्हि तत्र निष्कलुषं चित्तं जायते, तेनापि मुक्तिः। वीर रसस्य
पुरुषार्थः धर्मः वर्तते। तो यत्र यत्र वीररसः तत्र तत्र धर्मपुरुषार्थे प्रवृत्तिः अवश्यमेव स्यात्, अन्यथा वीररसो नास्ति। केवलं युद्धानां वर्णने वीररसो न भवति। यदि केवलं रूसदेशेन आक्रमणं कृतं यूक्रेनोपरि एतस्य ओजस्वी वर्णनं यदि क्रियते तर्हि तत्र का पुरुषार्थप्राप्तिः? अत्यन्तमेव नीचं कार्यं तेन कृतं। कश्चित् देशः वर्तते, विना कारणं यदि अन्य शक्तिशाली देशः आक्रामति तर्हि एतस्य वर्णनेन का पुरुषार्थप्राप्तिः? एतस्य गुणगानेनापि का पुरुषार्थप्राप्तिः? तत्र वीररसः चतुर्विधः भवति, त्रिविधो वा भरतमुनिना कीर्तितः। तत्र दानवीरो, धर्मवीरो, दयावीरो, युद्धवीरश्च। यत्र दानस्य प्रवृत्तिर्भवेत् वीररसकाव्यस्य पाठेन, यत्र दयायां प्रवृत्तिर्करुणायां प्रवृत्तिर्भवेत् काव्यपाठेन, यत्र धर्मे प्रवृत्तिर्भवेत् काव्यपाठेन, तत्र तत्र उत्साहः स्थायी भावः वर्तते। तो कस्मिंश्चिदपि सत्कार्ये कस्यचिदापि सत्कार्यस्य कृते यः उत्साहः वर्तते स एव उत्साहः वीररसस्य स्थायी भावः वर्तते। अतएव अस्माकं चित्ते सत्प्रेरणाम् आविष्करोति वीररसकाव्यं। केवलं युद्धवर्णनेषु वीररसकाव्यं न भवति। अस्माकं पाठ्यक्रमे यत्र यत्र वीराणां वर्णनं, यत्र यत्र युद्धप्रयाणं, यत्र यत्र युद्धं, तत्र तत्र वीररसम् इति अध्याप्यते। किन्तु भरतमुनिसम्मतं यद् वीररसस्वरूपं भवति तत्र तु धर्मे प्रवृत्तिः अवश्यं स्यात्, करुणायां, दयायां, दाने प्रवृत्तिः अवश्यमेव स्यात्। यदि युद्धमपि करणीयं तर्हि अन्यायस्य उन्मूलनाय युद्धं क्रियते, तदानीमेव वीररसः तत्र स्यात्। यदि कश्चन खलः युध्यति, दुष्टः युध्यति, तस्य यदि ओजस्वी वर्णनं क्रियते तर्हि तेन तु यः वीररसः भविष्यति तेन पुरुषार्थप्राप्तिर्न स्यात्। आधुनिकेषु चलच्चित्रेषु क्रूराणां खलनायकानाम् अत्यन्तम् ऊर्जस्वी वर्णनं क्रियते, चित्रणं क्रियते। जनाः पश्यन्ति एते खलनायकाः दुष्टाः किं किं कुर्वन्ति, बलात्कारं कुर्वन्ति। किन्तु तत्र यदि वीररसः तादृशः कदापि भवितुं नैव शक्यते तत्र। अतएव रससिद्धान्तस्य यद् मौलिकं स्वरूपं वर्तते तत्र पुरुषार्थबोधेन अवश्यमेव तत्र सम्बद्धं वर्तते। एते चत्वारो ये मूलरसाः सन्ति तेभ्यो रसेभ्यो प्रत्येकं रसेन अन्ये अवान्तररसाः जायन्ते। शृङ्गारात् हास्यः, वीराच्च अद्भुतः, रौद्रात् करुणः, बीभत्साच्च भयानकः इति भरतमुनिना तत्र कारिकासु रसाध्याये उक्तम्। एवं अष्टौ रसाः ये भवन्ति, पर्यन्ते च नवमः शान्तरसः भवति इति अस्माभिः नाट्यशास्त्रात् वैकल्पिकपाठेन ज्ञायते। अभिनवगुप्तेन तदेव स एव पाठः स्वीकृतः। किन्तु अष्टरसानामपि यदि स्वीकृतिर्भवति तर्हि सर्वेषामपि रसानां मोक्षे प्रवृत्तिर्भवति। मोक्षपुरुषार्थे एव सर्वेषामपि अष्टरसानाम् अन्ततः प्रवृत्तिर्भवति। अतएव शान्तरसस्तु महारसः पर्यन्ते भवत्येव इति रसस्य स्वरूपं यद् वर्तते नाट्यशास्त्रे तद् मनुष्याणां मोक्षाय रसास्वादनं भवति। केवलम् आनन्दाय, सुखप्राप्तये, चित्तरञ्जनाय अहं नाट्यं विलोक्य सुखी भवामि, किञ्चित् एण्टर्टैन्मेण्ट् मया करणीयम् इति धिया यद् भरतमुनिसम्मतं नाट्यं वर्तते, नाट्यवेदो यो वर्तते, तस्य विनियोगः एतादृशः नैव वर्तते। तत्र दर्शनं किमपि वर्तते तद् दर्शनं सर्वथा तार्किकदृष्ट्या मनुष्यस्य मुक्तिमार्गः कथं प्रशस्यते नाट्यस्य अभ्यासेन इति तत्र अस्मान् दर्शयति। एतद् ये सम्यक् अभ्यासं कुर्वन्ति नाट्यविद्यायाः, नाट्यकलायाः, काव्यकलायाः अपि ये सम्यक् अभ्यासं कुर्वन्ति तेषां सर्वेषां कृते मुक्तिमार्गः प्रशस्यते, प्रशस्तः भवति इति अस्माभिर्ज्ञायते। इति एकः बिन्दुः मम व्याख्यानस्य मया उत्थापितः। अन्यः यः बिन्दुर्वर्तते यद् नाट्यशास्त्रम् इदानीं किमर्थम् अस्माभिः अध्येतव्यं, किमर्थं नाट्यस्य भरतमुनिसम्मतस्य अभ्यासः, रङ्गप्रयोगाः वा अस्माभिः करणीयाः, सिद्धान्तः, प्रयोगश्च इति एतौ परस्परम् अनुबद्धौ। बिना सिद्धांत के प्रयोग नहीं, बिना प्रयोग के सिद्धांत नहीं। नाट्यशास्त्र का सिद्धांत शास्त्र यदि पढ़ते हैं
तो प्रयोग अवश्य सीखना चाहिए, प्रयोग में गति होना ही चाहिए। यदि प्रयोग सीखते हैं तो शास्त्र में गति होना ही चाहिए। इयमेव अस्माकं परंपरा वर्तते। प्रयोग प्रधानम यद्यपि नाट्यशास्त्रं वर्तते, किंतु सिद्धांतं विना तो प्रयोगो न भवति। यदि सिद्धांता नैव ज्ञायन्ते तर्हि प्रयोगः कथं कस्मात् भविष्यति। अतएव नाट्यशास्त्रस्य अध्ययनेन सिद्धांतानां ज्ञानेन प्रयोगे तेषां परिणति कथं नया इति विचारः प्रयोगानां च अस्माभिः अभ्यासः। इयमेव वस्तुतः नाट्यशास्त्राध्ययनस्य प्रयोजनं साफल्यं च वर्तते। अस्माकं पाठ्यक्रमेषु नाट्यशास्त्रस्य विनियोगः विनिवेशः यथोचितं नैव जातः इदानीं यावत्। इदानीं क्वचित् नाट्यशास्त्रं पाठ्यक्रमेषु योजितं। नाट्यशास्त्रं यदि केवलं केचन अध्यायाः योजिताः, किन्तु तस्य प्रयोगः कथं भवति इति प्रशिक्षणपूर्वकं नैव प्रदर्शितं, तर्हि तेनापि नाट्यशास्त्रस्य अध्ययनं सम्पूर्णं नैव भवति। संस्कृतनाटकाः अध्याप्यन्ते, कालिदासस्य शाकुन्तलम् अध्याप्यते, किन्तु कालिदासस्य शाकुन्तलस्य रङ्गे प्रयोगः, रङ्गमञ्चे प्रयोगः कथं भवेत् इति सोदाहरणं यदि नैव व्याख्यायते तर्हि अध्यापनं पूर्णं न भवति। यतोहि नाटकं तु प्रयोगाय भवति, केवलम् अध्यापनाय, केवलं काव्यरूपेण श्रव्यकाव्यरूपेण आस्वादनाय नैव भवति। कालिदासेन एतदर्थं तु नाटकं स्वकीयं नैव लिखितं यत् अस्माकं शास्त्रीपाठ्यक्रमेषु मम नाटकस्य अध्यापनं भवेत्। तेन तु विद्वत्परिषदः पुरतः मम नाट्यस्य प्रयोगः स्यात् इति ध्यैव नाट्यं प्रणीतं। तो सा रंगदृष्टि रंगसृष्टि समग्रेपि शाकुन्तले अनुस्यूता सा यावन्नैव ज्ञायते। नाट्यशास्त्रस्य अनुशीलनेन यत् प्रयोगः कथं स्यात्, तत्र शकुन्तला प्रियंवदा अनुसूया च घटम् आदाय पादपसेचनं कुर्वन्ति प्रथमे अध्याये। एतस्य अभिनयः कथं स्यात् इति नाट्यशास्त्रस्य अध्ययनेन अस्माभिः आङ्गिकानां हस्तानां कथं तत्र विनियोगः स्यात्, तत्र कथं नलिनी पद्मकोश इति हस्तः तत्र घटेन पादपसेचने विनियुक्तः स्यात् इति नाट्यशास्त्रस्य अनुशीलनेन ज्ञायते। कथं रथः तत्र प्रविशति, रथेषु उपविष्टः सारथी कथं प्रविशेत् इति। तत्र साक्षात् काष्ठनिर्मितः महान् रथस्तु नाट्यशास्त्रसम्मते रङ्गमञ्चे प्रवेशयितुं न शक्यते, किन्तु मनुष्यस्य अभिनेतुः काय एव रथायते, तस्य चित्तं रथायते, तेन यादृशः अभिनयः तेन कर्तुं शक्यते। तादृशः अभिनयः यान्त्रिकरथस्य प्रवेशेन नैव स्यात्। तादृशः प्रभावः दर्शकेषु यान्त्रिककृत्रिमरथस्य रङ्गमञ्चे प्रवेशेन नैव स्यात्। तेन कृत्रिमः चमत्कारः स्यात्। अस्माभिः रथनिर्माणपुरस्सरं महान् रङ्गमञ्च निर्मितः, तत्र साक्षात् रथः अस्माभिः प्रवेशितः, किन्तु तेन नाटकस्य रसास्वादः कथं स्यात्। जनाः रथम् अवलोकयिष्यन्ति, किन्तु दुष्यन्तस्य मनसि किं वर्तते, सारथी किं चिन्तयति इति या चिन्ताधारा अभिनयेन समन्विता जायते। तेन सह असौ हस्तसञ्चालनेन कथम अभिशवः तेन गृह्यन्ते, कैसे लगाम खींचता है, कैसे घोड़ों को बढ़ाता है। अभिनेता स्वयमेव अश्वायते, स्वयमेव रथायते, तेन किंचित विश्वं मनुष्यस्य रचना शक्त्या उन्मीलितं जायते रंगमंचे इति। एतादृशः रंगमंचः नाट्यशास्त्रस्य यः वर्तते, मनुष्यस्य या अलौकिकी सृष्टिर्वर्तते, यत् केवलं संकल्पमात्रेण जगन्निर्मातुं शक्नोति मनुष्यः। तो रंगमंचेपि अभिनेता स्वकीये चैतन्ये विश्रान्तः सन्, समाधौ स्थितः सन् अलौकिकं किमपि विश्वं निर्माति। इयम् एतादृशी सिद्धिः नाट्ये भवति। तो एतादृश्याः सिद्धेः अभ्यासः पूर्वम् अस्माकं ये नटाः, अस्माकं ये सूत्रधारा ते कुर्वन्ति स्म, कारयन्ति स्म। तेन नाट्यशास्त्रस्य या अपूर्वता क्वचित् आसीत् प्राचीनकाले, सा अपूर्वता अस्माभिः पुनः आविष्करणीया। अतएव तस्याः अपूर्वतायाः आविष्करणं यदि भवति, तस्याः कृते नाट्यशास्त्रस्य अस्माभिः अध्ययनं करणीयं। काचिन भूमिका निर्मीयते, क्वचित् नाट्यशास्त्रसम्मताः प्रयोगाः भवन्ति, तेन एतादृशी संभावना उन्मीलति यत् भरतसम्मतेन प्रयोगेन वास्तविकं नाट्यं कीदृशं वर्तते, संस्कृतनाट्यं कीदृशं वर्तते इति तस्य अलौकिकता समस्तेन संसारेण ज्ञायेत इति। एतादृशी संभावना इदानीम् उन्मीलति। तो भवद्भिः कार्यशाला आयोज्यते, अस्याः संभावनायाः आविष्कारः स्यात् इति। इदानीं याः काचन युक्तयः इदानीमपि आधुनिके रङ्गमञ्चे प्रभवन्ति, ता
नाट्यशास्त्रे या वर्णिता तासां युक्तीनां तादृशानां विधानानां किञ्चित् चर्चां करोमि। अस्माभिः लोकनाट्येषु अवलोक्यते यद् नाट्यारम्भात् प्राक् किमपि अनुष्ठानं क्रियते। क्वचित् लोकनाट्ये जात्रानाट्यं वङ्गदेशे भवति, अन्यानि नाट्यानि भवन्ति। अस्माकं गुजराते भवई नाट्यं भवति, मालवादेशे माचनाट्यं भवति, कश्मीरेषु तत्र खयालनाट्यं भवति, राजस्थानेषु वा दक्षिणेषु कूडियाट्टं वर्तते, कथकली वर्तते इति बहूनि नाट्यरूपाणि पारम्परिकाणि क्षेत्रीयनाट्यरूपाणि भवन्ति। तेषु नाट्यारम्भात् पूर्वं किमपि अनुष्ठानं क्रियते। क्वचित् इन्द्रपूजा, इन्द्रध्वजा आनीयते, इन्द्रपूजा क्रियते। मणिपुरे भवतां बङ्गप्रान्तस्य समीपं वर्तते मणिपुरे, तत्र लाई हरौबा बारे छहरिया भावना इति लोकनाट्यरूपाणि बहूनि तत्र सन्ति। तेषु लोकनाट्यरूपेषु ध्वजः आनीयते, तत्र इन्द्रस्य ध्वजः एतत् कथ्यते, तस्य पूजा विधीयते। एतत् जर्जरपूजनं नाट्यशास्त्रे निर्दिष्टं। पूर्वरङ्गे यानि ऊनविंशतिः अङ्गानि भरतमुनिना प्रतिपादितानि नाट्यशास्त्रस्य 5मे अध्याये, तेभ्यः ऊनविंशति अङ्गेभ्यः बहूनि अङ्गानि अस्माकं पारम्परिकलोकनाट्येषु इदानीमपि प्रयुज्यन्ते। नान्दी प्रायशः सर्वत्र विधीयते, किमपि मङ्गलाचरणम् इदं प्रथमतया विधीयते। क्वचित् सूत्रधारः विदूषकश्च वार्तां कुर्वतः लोकनाट्येषु अपि एतद् भवति। भरतमुनिना नाट्यशास्त्रे पूर्वरङ्गस्य अङ्गेषु त्रिगतं वर्णितं। सूत्रधारो विदूषकः पारिपार्श्विकश्च एते त्रयोपि मिलित्वा किञ्चित् अत्यन्तमेव हास्यपूर्णां कथां वार्तालापं वा कुर्वन्ति। तेन दर्शकानां प्रेक्षकाणां चित्तरञ्जनं भवति। किन्तु वस्तुतः ऊनविंशतिः अङ्गानि यानि भरतमुनिना 5मे अध्याये वर्णितानि, तेषु कथं मनोवैज्ञानिकदृष्ट्या दर्शकाः सन्नाह्यन्ते, दर्शकाणां कथं तत्परता स्यात्, यन्नाट्यं परस्तात् प्रयुज्यते, यस्य नाटकस्य प्रयोगः स्यात्, तस्य कृते मनोभूमिः तेषां निर्मिता स्यात् इति काचन अत्यन्तमेव तार्किकी पद्धतिः तत्र पूर्वरङ्गस्य ऊनविंशतिः अङ्गेषु तत्र अङ्गीकृता वर्तते। भरतमुनि प्रतिपादितेषु एतेषु अङ्गेषु तत्र परवर्तिषु ग्रन्थेषु क्वचित् 22 अङ्गानि प्रतिपादितानि। परवर्तिनि काले तु एतदपि उक्तं साहित्यदर्पणकारेण वा अन्यैर्वा, यद्यप्यङ्गानि भूयांसि पूर्वरङ्गस्य नाटके तत्रावश्यं कर्तव्या। नान्दी तु देवप्रिया इत्यादि किमपि कथितं, यद् अङ्गानि तु भूयांसि भवन्ति। क्वचित् 29 अङ्गानि भवन्ति, क्वचित् 22 भवन्ति। किन्तु यदि सर्वाणि अङ्गानि नैव अनुष्ठातुं शक्यन्ते तर्हि नान्दी अवश्यं विधातव्या। सा नान्दी इदानीमपि सर्वत्र भवत्येव। यदि ये भरतमुनेः नाट्यशास्त्रं नैव अधीतवन्तः ते अपि यदा नाट्यं कुर्वन्ति तदा किञ्चित् मङ्गलाचरणं कुर्वन्ति। यदि साक्षात् मङ्गलाचरणं नैव कुर्वन्ति तर्हि मनसि सर्वे अभिनेतारः प्रार्थनां कुर्वन्ति यद् अस्माकं नाट्यं साफल्यं प्राप्येत। भरतमुनिना अत्यन्तमेव वैज्ञानिकरूपेण 29 अङ्गानां संयोजनं कृतं। कथं ये वादकाः स्युः कथं ते आगमिष्यन्ति, कथं ते किञ्चित् वादनं करिष्यन्ति, क्वचित् तन्त्रीं ते सारिष्यन्ति, आश्रावणा, वक्त्रप्राणी, सङ्घोटना इत्यादीनि अङ्गानि यानि भरतमुनिना प्रतिपादितानि, तानि दर्शकाः तत्र यदि पूर्वं ये आगताः तेषु औत्सुक्यं जागरितं जायते, यत् किमपि तत्र प्रस्तूयते, किञ्चित् आरभ्यते इति ते उन्मुखा भवन्ति। दर्शकानां नाट्योन्मुखता सम्पादनाय क्रमशः एकैकम् अङ्गं तत्र आनीतम्। अन्ततश्च प्ररोचनाया अन्तिमेषु अङ्गेषु आयाति। तेन तु नाट्यस्य प्रस्तूयमानस्य नाटकस्य अवतारणैव विधीयते, किञ्चित् तस्य विषयवस्तु सङ्केत्यते इति या पद्धतिः तत्र अङ्गीकृता वर्तते सा क्वचित् आधुनिकेषु नाटकेषु आधुनिकरङ्गमञ्चेपि उपादेया स्यात्। यतोहि बङ्गप्रान्ते शम्भुमित्रो नाम महान् कश्चन अभिनेता नाट्यनिर्देशकः सञ्जातः। वस्तुतः संसारस्य सर्वश्रेष्ठेषु अभिनेत्रीषु नाट्यनिर्देशकेषु वा तस्य गणना अस्माभिः कर्तुं शक्यते। शम्भुमित्रः भवद्भिः अध्ययनं करणीयं। महान् अभिनेता, महांश्च नाट्यनिर्देशकः। तस्य भार्या सावलीमित्रा, सापि अत्यन्तमेव महती नाट्यनिर्देशिका बभूव। सः नाट्यकारोऽपि आसीत् शम्भुमित्रः। तस्य नाटकं वर्तते बङ्गभाषायां काञ्चनरङ्ग।
काञ्चन रङ्ग इति नाटकं वर्तते, अध्येतव्यं भवद्भिः। बङ्गदेशे भवन्तः सन्ति, बङ्गभाषायाम् अध्येतुं शक्यते। मया तु हिन्दी अनुवादः तस्य नाटकस्य दृष्टः। नाटकं मया नैव पठितम्। अहं नाटकावलोकने यदा यदा श्रेष्ठानां नाटकानां रङ्गमञ्चे प्रयोगः भवति तत्र मम रुचिर्वर्तते। तु काञ्चन रङ्ग नाटकस्य शम्भुमित्रप्रणीतस्य हिन्दीभाषायां प्रयोगो मया दृष्टः। तत्र मया दृष्टं यत् सूत्रधारा नटी च आगच्छतः प्रस्तावनायां। तो सूत्रधार इत्येव तस्य संज्ञा तैः हिन्दी अनुवादे विहिता। नटी इत्येव तस्य महिला अभिनेत्र्याः संज्ञा तैः विहिता तत्र हिन्दी अनुवादे। सम्यक् अभिनयः कृतः। अत्यन्तमेव प्रभविष्णुनाटकं वर्तते, अत्यन्तमेव रोचकं वर्तते, मार्मिकमपि वर्तते। किन्तु प्रस्तावना तत्र विहिता। प्रस्तावना यथा भरतमुनिना प्रतिपादिता तादृशी प्रस्तावना शम्भुमित्रेण तत्र काञ्चनरङ्गनाटके योजिता। अन्येषु नाटकेषु अपि तेन क्वचित् योजिता स्यात्, अहं नैव जानामि। मया तु एकमेव तस्य नाटकं दृष्टं। किन्तु रवीन्द्रनाथ ठक्कुरस्य नाटकानि क्वचित् मया अधीतानि। तेष्वपि भरतनाट्यसम्मतं नाट्यस्वरूपं रवीन्द्रनाथेन तत्र आनीतं। बहवः अभिप्रायाः तेन भरतमुनेः नाट्यशास्त्रात् गृहीताः। यतोहि महान् विद्वान् आसीत्। भारतीयस्य नाट्यस्य कीदृशं स्वरूपं स्यात् इति तेन विचारः कृतः। तो तेन कथितं यत् यत् पार्सी रङ्गमञ्चे तत्र क्वचित् पाश्चात्यप्रभावेन कर्टेन्, ड्राप् कर्टेन्, तत्र जवनिकायाः पर्दा इत्यस्य प्रयोगः क्रियते, सः अस्माकं परम्परासम्मतः न वर्तते। किमपि तत्र व्यवधानं न भवेत्। प्रेक्षकाणाम् अभिनेत्रीणां च मध्ये किमपि व्यवधानं न स्यात्। इयम् अस्माकं परम्परा वर्तते। तो प्रेक्षकाः सर्वम् अवलोकयेयुः यत् कथम् अनुपमं विश्वं विरच्यते अभिनेत्रिणा इति या परम्परा वर्तते। तो प्रेक्षकाणाम् अभिनेत्रीणां च तत्र सामंजस्यं भवति। दे बोथ शेयर द इक्वल स्पेसेस, साझेदारी उनकी बराबरी की होती है इति एतादृशः यः रङ्गमञ्चः भरतमुनि कल्पितः वर्तते। तस्य किञ्चित् आभासः ये विदेशेषु इदानीं नाट्यनिर्देशकाः भवन्ति तेषां रङ्गकर्मणि, तेषां प्रयोगकर्मणि अस्माभिः दृश्यते यत् तेपि एतद् वाञ्छन्ति यत् एतद् व्यवधानम् अवगच्छेत्, वयं प्रेक्षकेषु सम्मिलिताः भवामः, प्रेक्षकाः अस्मासु सम्मिलिताः स्युः। एतत् किञ्चित् तत्र सामञ्जस्यम् उभयोः मध्ये भवेत्। यतोहि प्रेक्षकाः अपि रसानुभूतौ तथा एव संलग्नाः भवन्ति, सम्मिलिताः भवन्ति, यथा रसानुभूतेः सृष्टौ अभिनेतारः सम्मिलिताः भवन्ति इति एतत् किञ्चित् अपूर्वं दर्शनम् अभिनयस्य भरतमुनिना यत् प्रतिपादितं तस्य प्रयोगः कथम् अस्माभिः करणीयः इति भरतमुनिना अत्यन्तमेव विशदं नाट्यशास्त्रे प्रतिपादितं। तद् अस्माभिः नाट्यशास्त्रस्य अध्ययनेन ज्ञातुं शक्यते। मया बहूनि विवरणानि इदानीं परित्यज्यन्ते यत् कथं तेय्यम् इति केरलनाट्यरूपे पूर्वरङ्गस्य अस्माभिः अन्यथा प्रयोगः अवलोकयितुं शक्यते। कथं रामलीलायां, रासलीलायां वा आरात्रिकं भवति, प्रार्थनागीतानि भवन्ति। तमाशा इति महाराष्ट्रे यद् लोकनाट्यं वर्तते तत्रापि गणेशस्य, शिवस्य, पार्वत्याश्च वन्दना भवति। अनन्तरं च हास्यप्रस्तुतिः किञ्चित् सूत्रधारस्य तस्य सहायकस्य मध्ये क्रियते। तो नाट्यशास्त्रे यत् त्रिगतं वर्णितं पूर्वरङ्गाङ्गेषु तस्य प्रतिफलनम् अस्माभिः बहुषु लोकनाट्येषु विलोक्यते। यतोहि तानि लोकनाट्यानि भरतमुनेः नाट्यशास्त्रेण अनुबद्धानि सन्ति। भरतमुनेः नाट्यशास्त्रस्य परम्परा अस्माकं समग्रेपि भारते सङ्क्रान्ता। तेषु क्षेत्रीयनाट्यरूपेषु सङ्क्रान्ता। ये नाट्यशास्त्रस्य पंडिताः विद्वांसः आसन् तेषां तादृशी संगतिः, तेषां सान्निध्यम् एतैः लोकनाट्यकारैः अवाप्तं। यत् अस्माकं नाट्यशास्त्रस्य महान् रङ्गमञ्चः आसीत्, मार्गी रङ्गमञ्चः आसीत्, तस्य देशी रङ्गमञ्चेषु अपि महान् प्रभावः सञ्जातः। अतएव नाट्यशास्त्रं तादृशं वर्तते, तादृशो ग्रन्थः वर्तते यत् निखिलेपि भारते यस्य नाना नाट्यरूपेषु प्रभावः सञ्जातः। अतएव अस्माकं राष्ट्रीयो रङ्गमञ्चः अस्माकं नाट्यशास्त्रस्य अभ्यासेन, प्रयोगेण, अध्ययनेन च निर्मातुं शक्यते। इदानीं यादृशे रङ्गमञ्चे अस्माभिः प्रयोगाः विधीयन्ते
स रङ्गमञ्च सर्वथा नाट्यशास्त्रसम्मतो न भवति। क्वचित् क्वचित् नाट्यशास्त्रस्य अनुशीलनं कृत्वा तादृशो रङ्गमञ्चः निर्मीयते। अभिनयेपि क्वचित् क्वचित् नाट्यशास्त्रस्य विधानानि अभिनयपद्धतया आनीयन्ते, किन्तु समग्रस्य नाट्यशास्त्रस्य यत् स्वरूपं वर्तते अभिनयदृष्ट्या प्रयोगदृष्ट्या, तस्य अभ्यासाय साधना अपेक्षते। तो अस्माभिः तस्या साधनायाः कृतेपि तत्परता सन्नाहः तैयारी वा अस्माभिः करणीया, सन्नाहः करणीयः। यतोहि इदानीं विश्वं भरतमुनेः नाट्यशास्त्रस्य प्रायोगिकं किं स्वरूपं, सैद्धान्तिकं किं स्वरूपम् इति समग्रेपि विश्वे काचन जिज्ञासा इदानीं वर्तते। अस्माकं कृते अवसरः इदानीं वर्तते। एतदहं स्वकीयेन अनुभवेन वक्तुं शक्नोमि। यत्र यदा यदा संस्कृतनाट्यानि नाट्यशास्त्र सम्मतपद्धत्या आयोज्यन्ते, विदेशेष्वपि यदि आयोज्यन्ते, तदा जनानां तत्र वैदेशिकानां महती उत्सुकता भवति यत् भारतीयस्य नाट्यस्य मौलिकं स्वरूपं कीदृशं वर्तते। अस्माभिः एतत् कर्तुं शक्यते यत् भारतीयनाट्यस्य भरतमुनिसम्मतस्य नाट्यस्य मौलिकं यत् स्वरूपं वर्तते, तस्य प्रथमं सिद्धान्तानाम् अध्ययनं कृत्वा, नाट्यशास्त्रस्य अध्ययनं कृत्वा आविष्कारः, तस्य अवबोधः, अनन्तरं च तस्य प्रयोगः, अधीतिबोधः, प्रचारणम् इति दशा चतस्रः याः प्रतिपादिता अस्माकं विद्याभ्यासस्य। प्रथमम् अध्ययनं नाट्यशास्त्रस्य, अनन्तरं नाट्यशास्त्रस्य बोधः, अनन्तरं च रङ्गमञ्चे तस्य प्रयोगः, प्रचारः इति इयं दिक् वर्तते। तो सिद्धान्तस्य अध्ययनम् 21-दिवसपर्यन्तायां कार्यशालायां भवद्भिः विधीयते। एतत्तु अत्यन्तमेव रुचिरं वर्तते, स्वागतयोग्यं वर्तते। किन्तु अस्माभिः क्वचित् एतादृशः प्रयासः इदानीम् अवश्यं करणीयः यत् छात्राः प्रयोगज्ञानमपि तेन कुर्वन्तु। नाटकानाम् अध्यापनं यदि अध्यापकाः कुर्वन्ति संस्कृतनाटकानां, तर्हि नाट्यशास्त्रस्यापि अध्ययनं ते स्वयं कुर्वन्तु। तेन क्वचित् तेषां चित्ते आभासः भविष्यति यत् अस्य दृश्यस्य अभिनयः एतादृशः अभिमतः वर्तते। तेन तद् दृश्यं साक्षात् उन्मीलितम् अस्माभिः कक्षासु कारयितुं शक्यते। तो नाट्यशास्त्रस्य अध्ययनेन अस्माभिः नाट्यस्य, संस्कृतनाटकस्य अध्यापनं अधिकतरं रुचिरं सम्पादयितुं शक्यते। ये क्वचित् ये छात्राः सन्ति तेपि नाट्यस्य वाचिकस्य अभिनयं कुर्वन्तु। यत् तत्र 17 अध्याये भरतमुनिना अत्यन्तं सूक्ष्मदृष्ट्या पाठ्यालङ्काराः निरूपिताः, ते सर्वेषां कृते उपादेयाः। पाठः कथं करणीयः, कथं तत्र स्वराणाम् आरोहः अवरोहः भवेत्, तत्र अलङ्काराः पाठ्ये कथं भविष्यन्ति, तत्र उदात्त अनुदात्त स्वरित प्रगल्य इति चतुर्णां स्वराणां विनियोगः भवति नाट्यशास्त्रस्य पाठे। तत् सूक्ष्मतया भरतमुनिना विचारितं। कथं तत्र अर्पणं भवति, कण्ठस्य स्वरः कथम् अर्पितं भवति, कथम् उच्चैः गच्छति, क्वचित् नीचैः गच्छति इति, तत्र अर्पणं, दीपनं, प्रशमनम् इति अलङ्काराः तत्र वर्णिताः 17 अध्याये। ते सर्वत्र कवितापाठेपि अस्माभिः विनियोक्तुं शक्यन्ते। नाटकस्य संवादानाम् अस्माभिः यः अभिनयः क्रियते, वाचिकाभिनयः यः क्रियते, तत्रापि तेषां विनियोगः कर्तुं शक्यते। कक्षासु अध्यापने तेषां संवादानां यदि अस्माभिः तथा पाठः यदि क्रियते, तर्हि कथम् ऊर्जस्वी भवति नाटकं। चञ्चद्भुजभ्रमितचण्डगदाविघातश्चूर्णितोर्युगलस्य सुयोधनस्य स्त्यानावनद्धघनशोणितशोणपाणिः तंस्यति कचांस्तव देवी भीमः इति तत्र रौद्ररसः भीमसेनस्य वर्तते। तत् क्वचित् शृङ्गारः सूक्ष्मतया तत्र आगच्छति। द्रौपदीं प्रति द्रौपदीं सान्त्वयितुं कथयति, किन्तु अत्यन्तमेव ऊर्जस्वी कथनं वर्तते। तादृशमेव कथनं एतस्य श्लोकस्य पाठः कथं कक्षायां क्रियेत, कथं रङ्गमञ्चे क्रियेत इति अस्माभिः किमपि सामञ्जस्यं विधातुं शक्यते। तर्हि 17 अध्यायस्य ये संस्कृतनाटकानाम् अध्यापनं कुर्वन्ति, यदि ते नाट्यशास्त्रस्य 17 अध्यायं पठन्ति, वाचिकाभिनय अध्यायं यदि पठन्ति, तर्हि अध्यापनं तेषाम् अधिकतरं चमत्कारसमन्वितं जायेत। छात्राः उन्मुखाः भवितुं शक्नुवन्ति। बालकाः अपि, मध्यमाकक्षाणां बालकाः, प्राथमिकविद्यालयस्य छात्राः वा माध्यमिकविद्यालयस्य छात्राः वा अधिकतरं तत्र दत्तरुचयः स्युः। अस्माभिः नाट्यस्य अध्यापनं कथं करणीयम् एतदपि नाट्यशास्त्रस्य अनुशीलनेन अस्माभिः ज्ञातुं
शक्यते इति नाट्यशास्त्रस्य कापि प्रयोजनीयता आधुनिकस्य समाजस्य कृते आधुनिकशिक्षापद्धतेः कृते वरीवर्ति इति अस्माभिः वक्तुं शक्यते। अनन्तरं च न केवलं वाचिके अभिनये आङ्गिके अभिनये अपि बहवः तादृशाः युक्तयः भरतमुनिना प्रतिपादिताः। या अविज्ञातं क्वचित् आधुनिकैः कुशलैः नाट्यकर्तृभिः नाट्यकारैः वा रङ्गमञ्चकलाकारैः वा प्रयुज्यन्ते भरतमुनिना। तर्हि यः अभिनेता तत्र स्थितः वर्तते तेन किं करणीयं, तेन नाट्यायितं करणीयं, तेन कीदृशः अभिनयः तदानीं करणीयः यत् दर्शकाः एवमेव जानीयुः यत् एतदपि नाट्यमेव अग्रे सरति, तत् कथं तस्य स्वरूपं भवेत्। तो एक कालप्रकर्ष है तो समय काटने के लिए कुछ अभिनय करने लगता है, कोई पात्र नहीं आ पाया, कुछ हो गया, कोई दुर्घटना हो गई, तदानीम् अधिमञ्चं यः अभिनेता वर्तते तेन किं किं करणीयम् इति अभिनवगुप्तेन तु विस्तरशो व्याख्यानं कृतं। नाट्यायितस्य महत्स्वरूपं तेन उन्मीलितम्। इदानीमपि ये कुशलाः अभिनेतारः सन्ति ते एतादृशानां नाट्यायितप्रकाराणां क्वचित् निदर्शनं प्रयोजयन्ति। अत एव भरतमुनिना तार्किकदृष्ट्या सैद्धान्तिकदृष्ट्या ये भेदाः विवेचिताः तेषां ज्ञानेन अधिकतरं कुशलतया अस्माभिः एतादृशानां प्रयोगाणां निर्वाहः कर्तुं शक्यते इति वाक्यं सूचा अंकुरः शाखा नाट्यायितं निवृत्त्यंकुरश्च इति शारीराभिनयस्य षड्भेदाः। प्रत्येकं भेदः अत्यन्तमेव महनीयः वर्तते, सूक्ष्मः वर्तते, प्रतिभेदं नाट्ये उपयोगिता वर्तते। एतादृशानां भेदानां ये तत्र सामान्याभिनये चित्राभिनये वा नाट्यस्वरूपं भरतमुनिना प्रतिपादितं। एतद् एवमेव अन्या बह्व्यः युक्तयः सन्ति भरतमुनेः नाट्यस्वरूपे, किन्तु विशिष्य एतदेव कथनीयं वर्तते यद् अस्माकं भरतमुनिसम्मतस्य नाट्यवेदस्य भरतमुनिसम्मतस्य प्रयोगस्य आधुनिकैः ये प्रयोगाः विधीयन्ते तैः प्रयोगैः तेभ्यो प्रयोगेभ्यो वा किं वैलक्षण्यं, भरतमुनिसम्मतस्य नाट्यवेदस्य अद्वितीयता यूनिक्नेस् का वर्तते इति अस्माभिः विचारः करणीयः। तत्र एतदेव मया वक्तव्यं यत् पाश्चात्येषु पश्चिमदेशेषु यः रङ्गमञ्चः भवति, ये रङ्गप्रयोगाः भवन्ति, तत्र कालस्य यादृशं प्रतिपादनं भवति, कालस्य यत् स्वरूपं भवति, कालबोधो यो भवति सः एकरेखिको भवति। तत्र यूनिलीनियर टाइम भवति, एकरेखिकः कालबोधः समयबोधो वा तत्र भवति। यतोहि तेषां या दृष्टिर्वर्तते जीवनं प्रति सा एकरेखिकी दृष्टिर्वर्तते, एकाङ्गिनी दृष्टिर्वर्तते। तत्र समयः एवमेव गच्छति, समयः एकस्यां रेखायां तेषां जीवनबोधे गच्छति। इदानीं 6:00 जातं, मया उत्थाप्य प्रातराशः करणीयः, तत्पश्चात् अहम् 8 कार्यालयं गच्छामि इति एवमेव समयः एकरेखायां गच्छति। अस्माकं जीवनबोधे तत्र कालानाम् आवर्तः विवर्तः भवन्ति, चक्राकारा गतिः कालस्य भवति। तो तेन यः अतीतः सः वर्तमाने अस्माभिः साक्षात्कर्तुं शक्यते, वर्तमानस्य अतीते भविष्ये च अस्माभिः आनयनं कर्तुं शक्यते। एतत् अस्माकं भरतमुनिसम्मते नाट्यप्रयोगे यः भारतीयः कालबोधः युगबोधो वा वर्तते तस्य प्रयोगः अस्माभिः कर्तुं शक्यते। यतोहि संस्कृतनाट्ये एतादृशाः प्रसङ्गाः बहुशः आयान्ति यद् एकं यत् क्षणं वर्तते तस्य अभिनयः होरापर्यन्तम् अस्माभिः क्रियेत। यथा क्वचित् लोकनाट्येषु केरलनाट्येषु क्रियते यत् नायिका दृष्टा, तो नायिका या दर्शनम् एकस्मिन् क्षणे जातं प्रेम सञ्जातं, किन्तु अस्या अनुभूतेः अभिनयः तेन होरापर्यन्तं विधीयते येन दर्शकानाम् अवबोधः स्यात्। एकः क्षणः होरापर्यन्तं विस्तार्यते, क्वचित् एकः मासः एकस्मिन् क्षणे संक्षिप्यते इति कालं नर्त्यते। नटेन कालस्य नर्तनं कारयितुं शक्यते। ये कुशलाः कलाकाराः सन्ति, विद्वांसः सन्ति, ते कालं नर्तयितुं शक्नुवन्ति।
अन्ये ये जनाः भवन्ति सामान्याः जनाः ते कालाधीनाः भवन्ति, ते कालवशवर्तिनो भवन्ति, तेषां मुक्तिर्न भवितुं शक्नोति। यः कालाधीनः तस्य मुक्तिर्न भवति, यः कालं वशीकरोति तस्य मुक्तिः स्यात्। कवयः, कलाकाराः, विद्वांसः, नाट्यप्रयोक्तारः, नाट्यकाराः ये महान्तः प्रतिभासम्पन्नाः भवन्ति ते कालं वशीकर्तुं शक्नुवन्ति। एतद् अस्माकं कालबोधस्य दर्शनं वर्तते, एतद् जीवनदर्शनम् अस्माकं वर्तते। अथर्ववेदे कालसूक्तं वर्तते। कालो अश्वः वहति सप्तरश्मिः सहस्राक्षो यजिरो भूरिरेताः तमारोहन्ति कवयो विपश्चितः तस्य चक्रा भुवनानि विश्वा इति तत्र अथर्ववेदस्य 49तमे काण्डे कालसूक्तं यद् वर्तते, चतुपञ्चाशत्तमं यद् वर्तते तस्य प्रथमे मन्त्रे उक्तं तु कालः कश्चन महान् अश्वः वर्तते, स महता वेगेन धावति, तस्य चक्रा समस्तेषु भुवने परिभ्रमन्ति, समस्तानि भुवनानि तस्य चक्राणि सन्ति। कालस्य महतः कालदेवस्य यानि चक्राणि सन्ति, समग्राणि भुवनानि तानि सन्ति। तो तस्य सर्वत्र आरोहणं, सर्वत्र असौ आरूढः, सर्वम् अभिभवति असौ कालः। किन्तु ये विद्वांसः कवयः भवन्ति ते तं कालाश्वम् आरोहन्ति इति मन्त्रे ऋषिणा कथितम्। एवमेव ये कुशलाः, विदग्धाः, प्रतिभासम्पन्नाः नटाः भवन्ति ते कालम् आरोहन्ति, कालस्य आरोहणं कुर्वन्ति, कालं नर्तयितुं शक्नुवन्ति। संस्कृतनाटकानां नाट्यशास्त्रस्य अभ्यासेन कथं कालातिक्रमणं कर्तुं शक्यते, कालावशम् आनेतुं शक्यते, तेन अस्माकं मुक्तिः स्यात्। यतोहि कालः अस्माकं वशं गतः। कालस्य एकरेखिकी या गतिर्वर्तते तदधीना वयं नैव भवामः। कालस्य अनन्त्यं वयम् अनुभवामः, तस्य अनुभवं वयं कर्तुं शक्नुमः। तेन अस्माकं चैतन्यम् अनन्त्यं प्राप्नोति, अस्माकम् अनन्तस्य अनुभवः सञ्जायते। रसानुभूतेरपि एतदेव स्वारस्यं वर्तते यत् अनन्त्यस्य अनुभवः अस्माकं जायते। वैयक्तिकं यत् चैतन्यं वर्तते, संकोचः यः वर्तते चित्तस्य, सः अपगतः भवति। असीम्ना अनुभवः तत्र भवति, असीमचैतन्यस्य अनुभवः भवति। तेन इयमेव वस्तुतः ब्रह्मानन्दः अयमेव वर्तते। काव्येनापि प्रयोगेणापि एतत् प्राप्तुं शक्यते। यदि काव्येन प्राप्तुं शक्यते तर्हि नाट्यस्य प्रयोगः किमर्थं क्रियेत? यतोहि तत्र महान् क्लेशो भवति, अभ्यासः करणीयः भवति। किन्तु नाट्येन यथा असीमः आनन्दः, असीमचैतन्यस्य अनुभवः प्राप्तुं शक्यते, तथा अन्येभ्यः कलारूपेभ्यः, अन्येभ्यः काव्यविधाभ्यः तथा प्राप्तुं नैव शक्यते। एतदपि भरतमुनिः अस्माकं ये आचार्याः सन्ति ते उपदिशन्ति। यतोहि सन्दर्भेषु दशरूपकं श्रेयः। नाटकं सर्वासु साहित्यविधासु श्रेष्ठं वर्तते इति अस्माकं परम्परायां मन्यते। किमर्थं श्रेष्ठं वर्तते? तो यतोहि तस्य प्रयोगेण यथा चैतन्यस्य निष्कालुष्यं, चैतन्यस्य अनन्त्यावाप्तिः सञ्जायते, तथा अन्यासां काव्यविधानां, श्रव्यकाव्यविधानां श्रवणेन, अभ्यासेन, रचनया वा न जायेत। अतएव सर्वथा चैतन्यस्य आनन्त्याय नाट्यस्य अभ्यासः करणीयः। क्वचित् क्वचित् तस्य कृते साधना करणीया भवति, किन्तु फलं तु क्लेशफलेन हि पुनर्नवतां विधत्ते इति कालिदासेन उक्तं। महत्या साधनाया फलमपि तथैव महत्फलं स्यात् इत्येव उक्त्वा अत्रैव अहं विरमामि। भवद्भिः धैर्येण मदीयं वक्तव्यं श्रुतं। एतस्य कृते भूयो भूयो वर्धापनानि साधुवादाः। सर्वेभ्यो नमः।